आचारः परमो धर्मः, आचारः परमं तपः, आचारः परमं ज्ञानम्, आचारात् किं न साध्यते। सदाचारं साधयन्तः परमं तपः भजन्तः सज्जनाः समीक्षकाः गवीषद्विवेदी सप्रणामम् उपस्थितः अत्र। नवविचार संसिक्तं नवाचार संयुक्तं वार्तावल्याः नवं क्रमं समादाय अत्र सनमनं समुपस्थिता एषा अहं लता। लते, नवविचार संयुक्तः नवाचार संसिक्तः क्रमः तु नूनम् एव भविष्यति अद्य। सर्वादौ कार्यक्रमे किं विशिष्टं प्रस्तोष्यामः, प्रथमं तद्विषये संसूचयामः। अवश्यं। दर्शकाः यथा जानन्ति भवन्तः, सर्वादौ मङ्गलार्थ प्रतिपादकेन सुभाषितेन एव कार्यक्रमः समारभते। सिंहः शिशुरपि निपतति मदमलिन कपोल भित्तिषु गजेषु प्रकृतिरियं सत्त्ववताम् न खलु वयस्तेजसां हेतुः, न खलु वयस्तेजसां हेतुः। एक सिंह शावक भी बिना किसी भय और झिझक के एक मदमस्त हाथी के दीवार के समान बड़े और मलिन कपोलों को लक्ष्य कर आक्रमण कर देता है, क्योंकि तेजस्विता का कारण आयु नहीं अपितु पराक्रमियों का तो यह स्वभाव ही होता है। Even a cub of a lion fearlessly and unhesitatingly attacks the wall like dirtied cheeks of a frenzied elephant. This is due to the inherent nature of powerful and courageous living beings, and not at all due to their age and strength. पराक्रम प्रबोधकं सुभाषितमेतत् संसारे समाचर्यमाणं वीरता विषय माहात्म्यं स्मारयति माम्। एतत् हि सम्यक् स्मरणम्। दर्शकाः, साम्प्रतं देश विदेशेभ्यः संकलिताः गतसाप्ताहिकीः मुख्याः घटनाः अत्र सविशेषं प्रस्तुमः प्रवाहि स्वरेण। प्रधानमन्त्री नरेन्द्र मोदी अस्ति जापान प्रवासे। तत्र जापानस्य प्रधानमन्त्रिणा फुमियो किशिदा इत्यनेन सह हिरोशिमायां कृतवान् द्विपक्षीयां वार्तां। हिरोशिमायां च प्रधानमन्त्री महात्मा गान्धीवर्यस्य प्रतिमायाः अनावरणमपि कृतवान्। हिरोशिमा नगरे G7 इत्यस्य सम्मेलनस्य प्रथमे दिने रूस यूक्रेन युद्धं, जलवायु संकटम् अथ च महामारी इत्येतेषु समाह्वानेषु अभवत् चर्चा। चर्चायां तथ्यमेतत् प्रकाशितं जातं यत् यूक्रेन विरुद्धं रूसदेशद्वारा क्रियमाणं युद्धमस्ति अवैधम्, अनुचितम्, अकारणं च। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्याः प्रगति मैदान स्थले अन्ताराष्ट्रिय संग्रहालय दिवसावसरे अन्ताराष्ट्रिय संग्रहालय प्रदर्शन्याः उद्घाटनं कृतवान्। उत्तरखण्डे, दक्षिणखण्डे च आगामि राष्ट्रिय संग्रहालयस्य आभासीय यात्रायाः अपि समारम्भं सः कृतवान्। उपराष्ट्रपतिः जगदीप धनखडः चण्डीगढ़ स्थितस्य पञ्जाब विश्वविद्यालयस्य 70तमे दीक्षान्त समारोहे मुख्यातिथिरूपेण सम्मिलितः अभवत्। विश्वविद्यालयस्य कुलाधिपतिः एषः समिति सदस्यैः सह विविधोपवेशनानि कृतवान्। केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः सोमवासरे नवदिल्ल्यां विधायि प्रारूपणमाश्रित्य एकस्य प्रशिक्षण कार्यक्रमस्य उद्घाटनं कृतवान्। एतस्य कार्यक्रमस्य आयोजनं संवैधानिक संसदीयाध्ययन संस्थानद्वारा लोकतन्त्राय संसदीयानुसन्धान प्रशिक्षण संस्थानस्य सहयोग पुरस्सरमासीत्। कर्णाटक राज्यस्य वरिष्ठः नेता सिद्धारमैयाः स्वजीवने द्वितीयवारं मुख्यमन्त्रिपदासीनः अभवत्। DK शिवकुमारः अपि उपमुख्यमन्त्रिपदस्य शपथवचनं स्वीकृतवान्। हरिद्वार स्थिते केन्द्रीय संस्कृत विश्वविद्यालयस्य आदर्श योजनान्तर्गतं सञ्चालिते श्री भगवानदास संस्कृत महाविद्यालये राष्ट्रिय संगोष्ठ्याः आयोजनं शनिवासरे अभवत्। गोष्ठ्यां नूतन राष्ट्रिय शिक्षा नीतौ भारतीय संस्कृतेः, भारतीय भाषाणां च विकासाय चर्चा अभवत्। विश्वस्य प्रथमक्रमाङ्कस्य क्रीडकः राफेल नडाल इत्येषः आघातकारणात् फ्रेंच ओपन इत्येतस्याः टेनिस क्रीडा प्रतियोगितायाः स्वनिवर्तन सम्बन्धिनीम् उद्घोषणां कृतवान्। सः फ्रेंच ओपन टेनिस क्रीडा प्रतियोगितायां सर्वदैव अतीव उत्कृष्ट प्रदर्शनार्थं स्मर्यते। सद्यः प्रस्तुतेषु घटनाक्रमेषु पुनः स्मृतं मया। तत् किं विशिष्टं पुनः स्मृतं भोः? एतदेव यत् उदीयमानः भारतदेशः अनेकैः क्षेत्रैः सममेव प्रविधि क्षेत्रे अपि
तथैव सततं समुदीयमानः अस्ति इति। चितं गवीश यूनां देशः अस्ति भारतदेशः। ऊर्जा संभृताः भारतस्य युवानः प्रविधिकार्येषु अपि कीर्तिस्तम्भं रचयन्तः सन्ति। दर्शकाः प्रविधि क्षेत्र विशेषे किं किं नवं समाचर्यते इति सविस्तरं ज्ञातुं सरामः अग्रिमे प्रतिवेदन प्रस्तुतिक्रमे। वर्षम् 98,1920 मे मासिकः च 11 दिनाङ्कः। तदा हि सफलं पोखरण परमाणु परीक्षणं परमाणु ऊर्जायाः शान्ति विकासपरं प्रयोगम् आश्रित्य भारतस्य तात्कालिकं शक्त्यभियानं विश्वस्मिन् विश्वे समानीय सर्वान् विस्मितप्रायान् कृतवत्। यतः ततः एव आरब्धा भारतेन प्रविधि क्षेत्रे स्वगौरव प्रवर्धिनी विकासयात्रा। पोखरण परमाणु परीक्षण के जरिए भारत ने न केवल अपने वैज्ञानिक सामर्थ्य को साबित किया, बल्कि भारत के वैश्विक कद को एक नई ऊंचाई भी दी थी। भारत गौरववर्धकस्य शक्त्यभियानस्य साम्प्रतमेव जातानि 25 वर्षाणि। अथ ततः प्रभृति एव यथाशक्ति यथाक्रमं हि भारतेन विज्ञान प्रविधि क्षेत्रयोः आत्मसंवर्धकं स्वदेशे विकसितम् आविष्कारादिकं विश्वसमक्षं प्रस्तोतुं समारब्धम्। परं गतदशाब्दीतः विज्ञानेन प्रविधिभिः स्वदेशस्तरीयैः नवाचारैः च नूनं तत्र अभिनवा क्रांतिः एव आनीता अस्ति। सन 2014 से पहले पूरे देश में कुल मिलाकर के बायोटेक स्टार्टअप्स की संख्या मात्र और मात्र 50-55 थी, आज बढ़कर के 6000 हो गई। सन 2014 से पहले किसी ने सुना ना था अरोमा मिशन का अर्थ क्या है, पर्पल रेवोल्यूशन का अर्थ क्या है। आज लेवेंडर कल्टीवेशन के साथ जुड़े हुए किसानी के माध्यम से एग्रीटेक स्टार्टअप्स का एक नया वर्ग उभर करके आया है। एतस्मिन्नेव क्रमे देशस्य नवसन्ततिक्रमान् उन्नतप्रविधेः प्रयोगार्थम् आविष्कारार्थं च प्रेरयितुं किं वा 25 राष्ट्रियप्रविधिदिवसमालक्ष्य विशेषप्रदर्शनी अपि अचिरात् अनुष्ठिता। एतं राष्ट्रियप्रविधिदिवसविशेषमालक्ष्य रक्षादिक्षेत्रमाहात्म्यम् अतिरिच्य चिकित्सा सेवा स्वास्थ्यादि क्षेत्रेषु उन्नतोन्नतप्रविधीनां प्रयोगार्थं प्रशासनस्य प्रतिबद्धता तु प्रधानमन्त्रिणा अपि प्राबल्येन प्रदर्शिता। महर्षि पतंजलि का एक सूत्र है, परमाणु परम महत्व अंतः अस्य वशीकारः। यानी जब हम किसी लक्ष्य के लिए पूरी तरह समर्पित हो जाते हैं तो परमाणु से लेकर ब्रह्मांड तक सब कुछ वश में आ जाता है। अतएव 800,500 कोटि रूप्यकाणि एतदर्थं सन्ति उद्घुष्टानि, येन यथायथं वैज्ञानिक प्राविधिक क्षेत्रयोः उत्तरोत्तरं विकसत् भारतं सर्वथा हि आत्मनिर्भरं जायेत। एतदर्थम् अधुना रेयर अर्थ परमानेंट मैग्नेट प्लांट इत्येतत् समेत्य LIGO इंडिया, होमी भाभा कैंसर हॉस्पिटल एंड रिसर्च सेंटर, टाटा मेमोरियल हॉस्पिटल इत्येतेषाम् अवस्थितिः। फिशन मोलिब्डेनम 99 इत्यस्य उत्पादन सौविध्यं, नेशनल हैड्रॉन बीम थेरेपी इत्येतस्य सौविध्यं समग्रतः चिकित्सा क्षेत्रे अपि सर्वथा उत्कृष्टानाम् अत्याधुनिकानां च प्रविधीनां प्रयोगाः भारतं प्रविधिदृशा चिकित्सा स्वास्थ्य क्षेत्रेऽपि इतोपि प्रोन्नतं कुर्युः। स्वदेशस्तरीय विज्ञान प्रविधि प्रौद्योगिकी द्वारा भारतस्य वर्तमान वंशक्रमः नवाचारार्थं स्कूल टू स्टार्टअप्स इग्नाइट यंग माइंड्स टू इनोवेट इत्युद्घोषम् उररीकृत्य किं वा एतस्य प्रविधिवर्षस्य कृते ध्येयं मनसीकृत्य प्रवर्धते। एवं हि नूनं गतदशाब्दीतः नवाचारैः प्रविधिपरैः प्रयोगैः प्रवर्धमानं भारतं सर्वैः अक्षिसात् अस्ति क्रियमाणम्। वार्तावली वृत्तम् DD न्यूज़।
गवीश भारतीयानाम् एतादृशी प्रज्ञा संरचनात्मिकी च कार्यशैली भारतं भारतीय जनसंकुलं च इतोपि गौरवान्वितं कुरुतः। सर्वथा सत्यमुक्तम्। तेषु एव प्रज्ञावत्सु महनीय भारतीयेषु अन्यतमः कश्चन विज्ञानपटुः संस्कृतज्ञः च अद्य अस्माकं सहयोगिन्या दीप्ति शर्मणा सह संवादार्थम् अध्यन्तर्जालं समुपस्थितः अस्ति। आम्, विज्ञान संस्कृत क्षेत्रयोः कथंकारं कृतेन योगदानेन अतिथि महोदयः भारतं संस्कृत जगच्च गौरवान्वितं करोति इति ज्ञातुम् अग्रेसरामः। त्रिज्या प्रभाग विशेषं च प्रस्तुमः। प्रिय वीक्षकाः, अद्य अस्माभिः सह संवादाय अतिथित्वेन समुपस्थितः अस्ति डॉक्टर अनिल कुमार गौरीशेट्टी वर्यः। भवान् रुड़की स्थिते भारतीय प्रौद्योगिकी संस्थाने विज्ञान संस्कृत क्षेत्रयोः अद्भुतं कार्यं साधयन् अस्ति। संस्कृत भाषा वैज्ञानिकी भाषा इति मन्तव्यं सर्वथा सार्थकं कुर्वते भवते वार्तावली पक्षतः नमः। महोदय, भवान् भारतीय प्रौद्योगिकी संस्थाने भौतिक विज्ञान क्षेत्रे कार्यरतः अस्ति। अस्मत् दर्शकेभ्यः स्वकार्यक्षेत्र विषये सविस्तरेण बोधयतु कृपया। अहं नाभिकीय खगोल भौतिक शास्त्रे अपि कार्यं करोमि, यस्मिन् वयं ब्रह्माण्डे तत्त्वानां प्रचुरता, ताराभ्यः ऊर्जा निर्माणं, ब्रह्माण्डे विभिन्न तत्त्वानां संश्लेषणं च अवगन्तु प्रासंगिकानां परमाणु विक्रियाणाम् अध्ययनं कुर्मः। उच्चशक्तियुक्तानां रेडियोधार्मि स्तोत्राणाम् उपयोगेन अहं विभिन्न प्रकारस्य पदार्थेषु विकिरण प्रेरित प्रभावेषु अपि कार्यं करोमि। अहं टाटा मूलभूत अनुसंधान संस्थानं, भाभा अनुसंधान संस्थानम् इत्येतयोः सहकार्यं करोमि। विगतः 15 वर्षेभ्यः अहं IIT रुर्की इत्यस्य छात्राणां कर्मचारिणां च सहायेन संस्कृत भाषायाः भारतीय ज्ञान परंपरा इत्यस्य च प्रचारार्थं कार्यं करोमि। महोदय, न्यूरल मशीन ट्रांसलेशन अनेन विधिना भवान् संभाषण संस्कृतानुवाद प्रणाल्याः निर्माणं कुर्वन् अस्ति। का एषा परियोजना इति वयं ज्ञातुम् उत्सुकाः। So perhaps the primary translation may have to be fruit, and then based on context, fruit of action may have to be used. And one of the prerequisites to develop an effective translation system is availability of very large number of translated sentences for training the models. And in our project, which we are doing in collaboration with IIT Bombay, Ganesh Ramakrishnan Mahodayana Saha, we propose to generate the required data set of translated sentences as well as develop an automatic translation system for both Sanskrit Hindi and Sanskrit English. And we are trying to develop a bilingual corpus of Sanskritam Hindi sentences and extend them to major Indic languages for development of automatic translation systems from Sanskrit to Indic languages. So to summarize, we have following objectives in this project: to generate a corpus with millions of Sanskrit to Hindi and Sanskrit to English sentences, and develop a Sanskrit to Hindi translator using neural machine translation, and develop a Sanskrit to English translator and investigate translation to other Indic languages via two-step translation using Sanskrit to Hindi translator. महोदय, अद्यत्वे अनेकेषु भारतीय प्रौद्योगिकी संस्थानेषु भारतीय ज्ञान प्रणाल्याः विभागानां स्थापना क्रियमाणा अस्ति। किम् एतस्याः उद्देश्यम् अथवा के परिणामाः अपेक्ष्यमाणाः? एतत् सत्यम्. It is true that in the last few years, many IITs have started working in Indian knowledge system activities. However, it was Indian Institute of Technology Bombay which first started Cell for Science and Technology in Sanskrit way back in 2003, Vimshati Varshani Purve. It has been doing research and teaching courses in the fields of Indian mathematics, Indian astronomy, Sanskrit language, Paninian grammar, and philosophy of Sanskrit language. Later, due to sincere efforts by the Indian Knowledge System Division of Ministry of Education and then New Education Policy 2020, several IITs realized the importance of having IKS activities in an organized manner.
And the main objectives of IKS activities are twofold. Number one, designing the courses related to the IKS, and two, to carry out interdisciplinary research and train scholars in IKS areas such as Indian mathematics, linguistics, philosophy, astronomy, health, and architecture from an Indic perspective. And one of the expectations out of all these IKS activities is to identify traditional scholars in IKS areas, but do not have formal educational backgrounds, and having them as visiting faculty and professors of practice in respective IIT campuses will surely help in the integration of traditional knowledge within the academic curriculum. But there are two major challenges involved in promotion of Sanskritam and the Sanskrit-based knowledge systems like Ayurveda. One, delinking the Sanskrit language from sacredness. Second, clinical studies in the field of Ayurveda and traditional medicine. So one of the expectations is from time to time, the outcomes of these studies should translate into recommendations that are to be submitted to the policymakers in the fields of science, technology, and economics. And for your information, several IIT faculty members, they took the initiative in bringing out the knowledge available in different IKS areas to teaching and research level. For example, Arnab Mahodaya and Anurag Mahodaya from IIT Kanpur, Numesh Bolia Mahodaya from IIT Delhi, Ramanathan Mahodaya from IIT BHU, Ganesh Ramkrishnan Mahodaya from IIT Bombay, Venkateshwara Pai Mahodaya from IISER Pune, Aditya Kolachana from IIT Madras, Venkata Krishnan Mahodaya from IIT Mandi, Michelle Denino Mahodaya and Manasha Mahodaye from IIT Gandhinagar, Anuradha Chaudhary Mahodaye from IIT Kharagpur, Ganti Murthy Mahodaya from IIT Indore, several others. They are continuously working to find out solutions to some of the problems plaguing the country and in our nation from Indic perspective. So overall, with these IKS activities, we are expecting to create a positive attitude and confidence in the students' minds when it comes to the scientific knowledge evolved in our nation. महोदय, सांप्रतिके विज्ञान प्रविध्याधारिते युगे भारतीय ज्ञान राशीनां का उपादेयता अथवा का प्रासंगिकता? It is important for academicians, researchers, social scientists, policymakers to explore whether few ideas or solutions are available in Indian knowledge systems. For example, when in IIT systems, when we build boundaries for the campuses, many times we realize that we also build boundary in our minds when we interact with society just outside the IIT campus. जो IIT कैंपस के अंदर वातावरण दिखता है और जो IIT कैंपस का आउटसाइड जो दिखता है, बहुत अंतर है. ये अंतर हमारी शिक्षा व्यवस्था में पहले कभी था क्या, और ये अभी समाज के लिए अच्छा है क्या? For example, till a few centuries ago, the education in Bharat used to play a major role in integrating the different parts of society, as students used to take bhiksha from residences just outside their university campuses. Now, we may not replicate them, but certainly we need to seriously consider the spirit and idea behind the establishment of such an education system which has lasted for several centuries in our civilization. And Indian knowledge systems surely has the potential to improvise the education system and health-related technologies. For example, the kind of surgical instruments used by Sushruta and his successors, which are clearly mentioned in Sushruta Samhita, used in surgery practices, which is very nicely documented in a research paper published in the Nature Journal, which is a world-class journal. Though we may have lost many of approach adopted while making those instruments, it can certainly inspire the present and future generations for making better technologies. What is required is the mindset to appreciate the contributions made of our rishis and munis to make this world better through our knowledge systems. शोभनम. महोदय, संस्कृतम् आधृत्य गणित विषयम् अधीयमानेभ्यः युवजनेभ्यः भवतः कः सन्देशः? मखी भकी फकी धकी नखी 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 हज्जा शकी किस्गा झकी किग्वा ढकी किग्रा हक्या धकी किचा स्गा जा न्वा क्ला ता फा च कला अर्ध ज्याः. अत्र एकः विचित्रः शब्दः अस्ति.
ये भारतीय नृत्यस्य सह लालाक्षराणि न सन्ति. These are not words which denotes any Indian dance. अपितु गणितस्य खगोलशास्त्रस्य च प्रसिद्धस्य संस्कृतग्रन्थस्य एकः खण्डः अस्ति. So all these things really should inspire our younger generation working in Sanskritam and mathematics. In particular, संस्कृते कार्यं कुर्वतां युवानां कृते अहं मम व्यक्तिगतम् अनुभवं साझा कर्तुम् इच्छामि. मातृभाषा शुद्धिं वर्धयति. इदं प्रभावी एकीकरणकारकेषु अन्यतमम् अस्ति. Sanskrit can be very effective integrating factor in our nation. भारतीयत्वात् संस्कृतं शिक्षितुं प्रवर्धनं च अस्माकं स्वकीय दायित्वम्. For example, भारत माइनस संस्कृतम इज इक्वल टू इंडिया. यदि हम भारत को भारत जैसे बनाना चाहते हैं, अत्यंत आवश्यक है संस्कृत ज्ञान भारतीय ज्ञान परंपरा में जो भी निक्षिप्त ज्ञान है उसको समझना है और एकेडमिक डोमेन में लाना अत्यंत आवश्यक है. धन्यवादः महोदय. वार्तावली पक्षतः अहं भवद्भ्यः धन्यवचांसि समर्पयामि. धन्यवादाः. महान् सन्तोषः. पुनः धन्यवादः. साधु उत्तमः एषः संवादः. भारतस्य भारतीयानां च संरचनात्मिका प्रज्ञा न हि केवलं भारते प्रत्युत निखिले अपि संसारे अस्मान् गौरवान्वितं करोति. दर्शकाः साम्प्रतं कार्यक्रमे अग्रेसरामः. नवं स्पर्धागीतं च पुनः स्मारयामः. लते किमस्ति एतस्मिन् सप्ताहे नवं स्पर्धागीतम् इति स्मारयतु कृपया. वीक्षकाः, ये जो चिलमन है दुश्मन है हमारी इत्येतदस्ति साप्ताहिकं स्पर्धागीतम्. ये जो चिलमन है दुश्मन है हमारी, कितनी शर्मीली कितनी शर्मीली दुल्हन है हमारी. दर्शकाः, एतस्य मोहम्मद रफी स्वर विभूषितस्य गीतस्य गेयतानुकूलं संस्कृतानुवादं विधाय यथा शीघ्रं दिनद्वयाभ्यन्तरे एव प्रेषयितुं निवेद्यन्ते भवन्तः. ततः परम् एतस्य मासस्य 27 दिनाङ्के गीतानुवादस्पर्धायाः विजेतुः नाम्नः उद्घोषणा करिष्यते अस्माभिः. तावत् कार्यक्रमः कथमिव भवतां कृते रोचकः ज्ञानवर्धकः च सिद्ध्येत तदर्थं स्वीय प्रतिक्रियाः अवश्यं प्रेषयन्तु. अधुना अङ्कस्य अवसानवेला अत्रैव विरामं सूचयति. अतः पुनरपि अग्रिमे सप्ताहे अभिनवम् अङ्कम् आनेतुम् अधुना आज्ञापयन्तु अस्मान्. नमो नमः.
एक है जमीन मेरी, एक है मौका मेरा, इसमें सब